सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। श्री सूक्तम्। हरि ओम। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणाम् अश्वपूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपर्वये श्रीमादेवी युषतां कां जोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताभ्यो भवये श्रियं चन्द्रां प्रभासां यस्वां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मेण शतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽलबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उभयतु मां दैवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरराष्ट्रोऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां देशां लक्ष्मीं नाशयाम्यहम् आहुतिं च समृद्धिं च सर्वानिर्नोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशिनीम् ईश्वरीं सर्वभूतानां तामिहोपव्यये श्रियम् मनसा काममाभूतिं वाचा सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियधाम्यजः कर्दमेन प्रजाभूता मयि सम्भवकर्दमम् श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्तुषन्तु स्निग्धानि चिकली तपस मे गृहे निजद्देवी मातरं श्रियं वासे मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदाश्चष्माणविन्देयं पुरुषाणां यशुचिप्रयतो भूत्वा जहुव्यादाचमन्नम् सूक्तमवचदर्शमच श्रीकामसततं जपेद पद्मार्णे पद्मवरु पद्माक्षी पद्मसम्भवे तन्मे वदसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महागणे धनं मे लभतां देवी सर्वकामार्च्य देहि मे पद्मार्णे पद्मविद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकुले कल्पात्रपद्मं मयि सन्निधस्व पुत्रं पौत्रं धनं धान्यं मस्ताश्वाधिकमेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनर्मग्निर्धनर्वायु धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु मे वैनतेय सोमं पेव दुरत्राः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न वपो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेद सरसिजलले सरोजहस्ते धवलतरांशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे दृढमनुभूति प्रसिद्धिमयम् विष्णुपत्नीं च महादेवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दं श्रीदिश्लीति विश्रुताः ऋष्यश्रियपुत्राश्च श्रीदेवी देवतामला ऋणरोगादिदारिद्र्यपापक्षुतमृत्युवः भवशोकमनस्तापनश्चन्तु मम सर्वदा श्रीवर्चस्वामायुष्यमारोग्यं विदाक्षोपमानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते।
सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। श्री सूक्तम् हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणाम् अश्वपूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपर्वये श्रीमादेवी जुषतां कां जोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताभ्यो भवये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मेण शतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽलबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां दैवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरराष्ट्रोऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां देशां लक्ष्मीं नाशयाम्यहम् आहुतिं च समृद्धिं च सर्वानिर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशिनीम् ईश्वरीं सर्वभूतानां तामिहोपव्यये श्रियम् मनसा काममाभूति वाच सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियधाम्यजः कर्दमेन प्रजाभूता मयि सम्भवकर्दमम् श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्तुषन्तु स्निग्धानि चिकली तपस मे गृहे निजद्देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदाशुष्माणविन्देयं पुरुषाणां यशुचिप्रयतो भूत्वा जहुव्यादाचमन्नम् सूक्तमवदर्शनं श्रीकामसततं जपेद पद्मानने पद्मवरु पद्माक्षी पद्मसंभवे तन्मे वदसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महागणे धनं मे लभतां देवी सर्वकामार्च्य देहि मे पद्मानने पद्मविद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकुले कल्पात्रपद्मं मयि सन्निधस्व पुत्रं पौत्रं धनं धान्यं मस्ताश्वादिकमेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनर्मग्निर्धनर्वायु धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु मे वैनतेय सोमं पेव दुरत्राः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न वपो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेद सरसि जलले सरोजहस्ते धवलतरंशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे दृढमनुभूति प्रसिद्धमयम् विष्णुपत्नीं च महादेवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दं श्रीदिश्लीति विश्रुताः ऋष्यश्रियपुत्राश्च श्रीदेवी देवतामरा ऋणरोगादिदारिद्र्यपापक्षुतमृत्युवः भवशोकमनस्तापनश्यन्तु मम सर्वदा श्रीवर्चस्वामायुष्यमारोग्यं विदाक्षोपमानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके
शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। श्री सूक्तम् हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं विन्देयं रामश्वं पुरुषाणाम् अश्वपूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीं रूपवर्वये श्रीमादेवी जुषतां कां जोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताभ्यो भवये श्रियं चन्द्रां प्रभासां यस्वां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मेण शतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽलबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उभयतु मां दैवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरराष्ट्रोऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां देशां लक्ष्मीं नाशयाम्यहम् आहुतिं च समृद्धिं च सर्वानिर्नोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशिनीम् ईश्वरीं सर्वभूतानां तामिहोपव्रये श्रियं मनसा काममाभूति वाच सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियधाम्यजः कर्दमेन प्रजाभूता मयि सम्भवकर्दमम् श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्तुषन्तु स्निग्धानि चिकलितपस मे गृहे निजद्देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदाश्चष्माणविन्देयं पुरुषाणां यशुचिप्रयतो भूत्वा जहुव्यादाचमन्नम् सूक्तमजदर्शमच श्रीकामसततं जपेद पद्मार्णे पद्मवरु पद्माक्षी पद्मसम्भवे तन्मे वदसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महागणे धनं मे लभतां देवी सर्वकामर्च्य देहि मे पद्मार्णे पद्मविद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकुले कल्पात्रपद्मं मयि सन्निधस्व पुत्रं पौत्रं धनं धान्यं मस्ताश्वादिकमेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनर्मग्निर्धनर्वायु धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु मे वैनद्येय सोमं पेव दुरत्राः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न वपो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेद सरसि जलले सरोजहस्ते धवलतरंशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे दृढमनुभूति प्रसिद्धमह्यम् विष्णुपत्नीं च महादेवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दं श्रीदिश्लीति विश्रुताः ऋष्यश्रियपुत्राश्च श्रीदेवी देवतामला ऋणरोगादिदारिद्र्यपापक्षुतमृत्युपः भवशोकमनस्तापनश्चन्तु मम सर्वदा श्रीवर्चस्वामायुष्यमारोग्यं विदाक्षोपमानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। श्री सूक्तम् हरि ओम
हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणाम् अश्वपूर्वां रथमध्याम् अस्तिनादप्रमोदिनीं श्रियं देवीमुपर्वये श्रीमादेवी जुषतां कां सोऽस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियम् चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मेण सदां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽलबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां दैवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरराष्ट्रोऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां देशां लक्ष्मीं नाशयाम्यहम् आहुतिं च समृद्धिं च सर्वाणि नोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशिनीं ईश्वरीं सर्वभूतानां तामिहोपव्रये श्रियम् मनसा काममाभूतिं वाच सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियधाम्यजः कर्दमेन प्रजाभूता मयि सम्भवकर्दमं श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकलितपस मे गृहे निजद्देवी मातरं श्रियं वासे मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदाश्चस्माणविन्देयं पुरुषाणां यशुचिप्रयतो भूत्वा जहुव्यादाचमन्वहं सूक्तमजदर्शनं च श्रीकामसततं जपेद पद्मानने पद्मवरू पद्माक्षी पद्मसम्भवे तन्मे वदसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामर्च्य देहि मे पद्मानने पद्मविद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले कथपादपद्मं मयि सन्निधस्व पुत्रं पौत्रं धनं धान्यं मस्ताश्वादिकवेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनर्मग्निर्धनर्वायु धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु मे वैनद्येय सोमं पेव दुरत्राः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न वपो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेद सरसि जलले सरोजहस्ते धवलतरांशुगन्धमाल्यशोभे भगवति हरवल्लभे मनोज्ञेर्दृढमनुभूति प्रसिद्धमह्यम् विष्णुपत्नीं च महादेवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दं श्रीदिश्लीति विश्रुताः ऋष्यश्रियपुत्राश्च श्रीदेवी देवतामला ऋणरोगादिदारिद्र्य पापक्षुतमृत्युवः भवशोकमनस्ताप नश्यन्तु मम सर्वदा श्रीवर्चस्वामायुष्यमारोग्यं विदाक्षोपमानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते श्री सूक्तम् हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः
तां महावजातवेदो लक्ष्मीमपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणाम् अश्वपूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपर्वये श्रीमा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियो भवये श्रियम् चन्द्रां प्रभासां यस्वां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मेण शतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उभयतु मां दैवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरराष्ट्रोऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां देशां लक्ष्मीं नाशयाम्यहम् आहुतिं च समृद्धिं च सर्वाणि नोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशिनीं ईश्वरीं सर्वभूतानां तामिहोपव्रये श्रियम् मनसा काममाभूति वाच सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियधाम्यजः कर्दमेन प्रजाभूता मयि सम्भवकर्दमं श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकलितपस मे गृहे निजद्देवी मातरं श्रियं वासे मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदाश्चष्माणविन्देयं पुरुषाणां यश्चित्प्रयतो भूत्वा जहुव्यादाचमन्नम् सूक्तमदर्शनं श्रीकामसततं जपेद पद्मानने पद्मवरु पद्माक्षी पद्मसंभवे तन्मे वदसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामार्च्य देहि मे पद्मानने पद्मविद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले कल्पादपद्मं मयि सन्निधस्व पुत्रं पौत्रं धनं धान्यं मस्ताश्वादिकवेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनर्मग्निर्धनर्वायु धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु मे वैनद्येय सोमं पेव द्रुत्राः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न वपो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेद सरसि जलले सरोजहस्ते धवलतरांशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिगुणानुभूति प्रसिद्धमयम् विष्णुपत्नीं च महादेवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दं श्रीदिश्लीति विश्रुताः ऋषयश्रियपुत्राश्च श्रीदेवी देवतामला ऋणरोगादिदारिद्र्य पापक्षुतमृत्युपः भवशोकमनस्ताप नश्यन्तु मम सर्वदा श्रीवर्चस्वामायुष्यमारोग्यं विदाक्षोपमानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते श्री सूक्तम् हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमपगामिनीं
यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणाम् अश्वपूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपर्वये श्रीमा देवी जुषतां कां जोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताभ्यो भवये श्रियम् चन्द्रां प्रभासां यस्वां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मेण सदां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽलबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां दैवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरराष्ट्रोऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां देशां लक्ष्मीं नाशयाम्यहम् आहुतिं च समृद्धिं च सर्वाणि नोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गरीषिणीं ईश्वरीं सर्वभूतानां तामिहोपव्रये श्रियम् मनसा काममाभूति वाच सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियधाम्यजः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकली तपस मे गृहे निजद्देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदाश्वाणविन्देयं पुरुषाणां यश्चित्प्रयतो भूत्वा जहुव्यादाचमन्नहं सूक्तमजदर्शनं श्रीकामसततं जपेद पद्मानने पद्मवरू पद्माक्षी पद्मसंभवे तन्मे वदसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महागणे धनं मे लभतां देवी सर्वकामर्च्य देहि मे पद्मानने पद्मविद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले कल्पादपद्मं मयि सन्निधस्व पुत्रं पौत्रं धनं धान्यं मस्ताश्वादिकवेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनर्मग्निर्धनर्वायु धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु मे वैनद्येय सोमं पेव द्रत्राः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न वपो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेद सरसि जलले सरोजहस्ते धवलतरंशुगन्धमाल्यशोभे भगवती हरवल्लभे मनोज्ञे त्रिपुरनुभूति प्रसिद्धमयम् विष्णुपत्नीं च महादेवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दं श्रीदिश्लीति विश्रुताः ऋषयश्रियपुत्राश्च श्रीदेवी देवतामला ऋणरोगादिदारिद्र्य पापक्षुतमृत्युवः भवशोकमनस्ताप नश्यन्तु मम सर्वदा श्रीवर्चस्वामायुष्यमारोग्यं विदाक्षोपमानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते सर्वमंगलं मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते श्री सूक्तम् हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणाम्
अश्वपूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपर्वये श्रीमा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताभ्यो भवये श्रियम् चन्द्रां प्रभासां यस्वां ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मेण सदां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उभयतु मां दैवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरराष्ट्रोऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां देशां लक्ष्मीं नाशयाम्यहम् आहुतिं च समृद्धिं च सर्वाणि नोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशिनीं ईश्वरीं सर्वभूतानां तामिहोपव्यये श्रियम् मनसा काममाभूति वाच सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियधाम्यजः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकली तपस मे गृहे निजद्देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदाश्वाणविन्देयं पुरुषाणां यश्चित्प्रयतो भूत्वा जहुव्यादाचमन्वहं सूक्तमजदर्शनं च श्रीकामसततं जपेद पद्मानने पद्मवु पद्माक्षी पद्मसम्भवे तन्मे वदसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामर्च्य देहि मे पद्मानने पद्मविद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व पुत्रं पौत्रं धनं धान्यं मस्ताश्वादिकवेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनर्मग्निर्धनर्वायु धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु मे वैनतेय सोमं पेव द्रुत्राः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न वपो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेद सरसि जलले सरोजहस्ते धवलतरं शुभगन्धमाल्यशोभे भगवति हरवल्लभे मनोज्ञे त्रिपुरमनुभूति प्रसिद्धमयम् विष्णुपत्नीं च महादेवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दं श्रीदिश्लीति विश्रुताः ऋष्यश्रियपुत्राश्च श्रीदेवी देवतामला ऋणरोगादिदारिद्र्य पापक्षुतमृत्युपः भवशोकमनस्ताप नश्यन्तु मम सर्वदा श्रीवर्चस्वामायुष्यमारोग्यं विदाक्षोपमानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः।